श्रीपञ्चमुखी हनुमत् हृदयस्तोत्रम्। ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम्। ॐ श्री हनुमते नमः। ध्यानं समर्पयामि। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापः। सीतासन्तोषकरण नमो राघवकिङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशका नमो कैलासनिलय मलयाचलसंश्रया। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भवा। नमः सुग्रीव सचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण। सर्वदेवसुसंसेव्य मुनिसङ्घनमस्कृता। अर्जुनध्वजसंवास कृष्णार्जुनसुपूजिता। धर्मार्थकाममोक्षाख्या पुरुषार्थप्रवर्तका। ब्रह्मास्त्रवन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतवेतालनाशका। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमालीशापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय वर्णनीयगुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापः। सीतासन्तोषकरण नमो राघवकिङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशका नमो कैलासनिलय मलयाचलसंश्रया नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनोद्भवा नमः सुग्रीव सचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा सर्वदेवसुसंसेव्य मुनिसङ्घ नमस्कृता अर्जुनध्वजसंवास कृष्णार्जुनसुपूजिता धर्मार्थकाममोक्षाख्या पुरुषार्थप्रवर्तका ब्रह्मास्त्रवन्द्य भगवन् आहतासुरनायका भक्तकल्पमहाभुज भूतवेतालनाशका दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा नमः पम्पावनचर ऋष्यमूककृतालय धान्यमालीशापहर कालनेमिनिबर्हणा सुवर्चला प्राणनाथ रामचन्द्रपरायणा नमो वर्गस्वरूपाय वर्णनीयगुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापः। सीतासन्तोषकरणा नमो राघवकिङ्करा सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशका नमो कैलासनिलय मलयाचलसंश्रया नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनोद्भवा नमः सुग्रीव सचिव सीतासन्तोषकारणा समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं। वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण सर्वदेव सुसंसेव्य मुनिसङ्घनमस्कृता। अर्जुनध्वज संवास कृष्णार्जुन सुपूजिता। धर्मार्थकाममोक्षाख्या पुरुषार्थप्रवर्तका। ब्रह्मास्त्रवन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतवेतालनाशका। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमालीशापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय वर्णनीयगुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनि यमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापः। सीतासन्तोषकरणा नमो राघवकिङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशका। नमो कैलासनिलय मलयाचलसंश्रया। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भवा। नमः सुग्रीव सचिव सीतासन्तोषकारणा। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायका। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा। सर्वदेव सुसंसेव्य मुनिसङ्घनमस्कृता। अर्जुनध्वज संवास कृष्णार्जुन सुपूजिता। धर्मार्थकाममोक्षाख्या पुरुषार्थप्रवर्तका। ब्रह्मास्त्रवन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतवेतालनाशका। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमालीशापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय। वर्णनीयगुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापः। सीतासन्तोषकरण नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशका। नमो कैलासनिलय मलयाचलसंश्रया। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव। नमः सुग्रीव सचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षण। सर्वदेवसुसंसेव्य मुनिसङ्घनमस्कृता। अर्जुनध्वजसंवास कृष्णार्जुनसुपूजिता। धर्मार्थकाममोक्षाख्या पुरुषार्थप्रवर्तका। ब्रह्मास्त्रवन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतवेतालनाशका। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा। नमः पम्पावनचर ऋष्यमूककृतालय। धान्यमालीशापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय वर्णनीयगुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। श्रीपराशरसंहितान्तर्गते श्रीपराशरमैत्रेयसंवादे श्रीपञ्चवक्त्रहनुमत्हृदयस्तोत्रम् श्रीहनुमतार्पणमस्तु। ॐ श्रीहनुमते नमः।